शिशुसंस्कृतम् अक्षरमाला। रामः लिखति अ आ इ ई, कृष्णः लिखति उ ऊ ऋ, बाला लिखति ए ओ ऐ औ, अम्मः लिखति गोपीनाथः। का त्वं बाले काञ्चनमाला, कस्याः पुत्री कनकलतायाः, हस्ते किन्ते तालीपत्रं, का वा रेखा का खा ग घ, कस्त्वं बाला मोहनकृष्णः, कस्याः पुत्रो हेमलतायाः, हस्ते किं तत् लेखनफलकं, किं तल्लिखितं च छ ज झ, का त्वं बाले स्नेहलताहं, कस्याः पुत्री हंसलतायाः, हस्ते किं तत् लेखनपत्रं, किं वा लिखसि तट्ठडढ, कस्त्वं बाला दीनदयालुः, को वा जनको रामकिशोरः, हस्ते किं ते पुस्तकमेव, किं वा पठसि तत्थदध, का सा बाला प्रेमलता सा, कस्याः पुत्री कल्पलतायाः, हस्ते किं वा लेखनपत्रं, किं वा वदति पापा बाबा, श्रीशः लिखति यारालावा, माला पठति शशसः, सर्वो लिखति गाणानामीति, देवो नन्दति दृष्ट्वा सर्वं, देवो नन्दति दृष्ट्वा सर्वम्।